पुण्याहं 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 घृतकोशिकवचनशिवश्रीमानुच्युतानन्ददेव शर्मामद्यजमानस्य भरद्वाजशिवचनशिवश्रीमान् प्रमोद कुमार देव शर्माहं धर्मपत्नी आयुष्मती विजयिनी दिव्यामो भैरदम्पत्तिजातकुमारीस्य भल ना कौन तार प्रत्याशा नामधेयस्योः आयुरारोग्य ऐश्वर्य प्रत्यर्थं विद्या प्रत्यर्थं नमो भगवते अनंतनारायण प्रीतये विद्यारंभ कर्म कर्मारंभ क्रियते इत्यादि तदाह तदा तारवारं ग्रहण चित्राणां अमृतजुगस्तु सर्वे नवग्रह सम्यक् रूपेण एकादशस्था फलदा शुभं भवतु सर्वशुभानिर्भवन्तु। ओम नमो गणेश। फूल बेटा हाथ धोई दे नहीं हाथ धोई दे हाँ एक फूल था। ओम नमो गणेश विघ्नेश गिरिजानंदन प्रभु सर्व विघ्न विनाशाय सर्वसिद्धि प्रदो भव। कर्मं स्थूलतनु गजेन्द्र वदनं लंबोदर सुंदरं प्रस्यन्तेन व्यालोलमण्डोस्थलं दन्ताघात विदारितारिरुधिरे सुन्दरशुभाङ्गं वन्दे शैलसुता सुतं गणपति सिद्धिप्रदं कामदं। गणपतये नमः। କହିଦେଲୁ ନା? ଧନ କହିଦିଅ ଗଣେଶ ଧନ ଗଣେଶ ନମ ଗଣେଶ କହିଦିଅ। ଶିଖିଛୁ ନା? ହଁ। ହଁ ସେ ଶିଖିଛୁ। ହାତ ଯୋଡ଼ି ଦେ। ଗୁରୁ ବ୍ରହ୍ମା ଗୁରୁ ବିଷ୍ଣୁ ପଢିଦେ। ଓମ୍ ଗୁରୁ କହିଦିଅ। ବ୍ରହ୍ମା, ଗୁରୁ ବିଷ୍ଣୁ ଗୁରୁ ଦେବ ମହେଶ୍ୱର ଗୁରୁ ସାକ୍ଷାତ ପରମ ବ୍ରହ୍ମ ତସ୍ମୈ ଶ୍ରୀ ଗୁରବେ ନମଃ। ଶ୍ରୀ ଗୁରୁଦେବାୟ ନମଃ। ଓମ୍ ନମଃ ଶିବାଭ୍ୟାଂ ନବଯୌବନାଭ୍ୟାଂ ପରମ୍ପରା ନମଃ ଶିବାଭ୍ୟାଂ ନବଯୌବନାଭ୍ୟାଂ ନ।